प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ली स्थितस्य रक्तदुर्गे पराक्रमदिवस समारोहस्य उद्घाटनं करिष्यति। एषः समारोहः 9 दिनानि यावत् प्रचलिष्यति। प्रधानमंत्री पर्यटन मन्त्रालयस्य भारतपर्वणः आंकिकीय शुभारम्भम् अपि करिष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य राष्ट्रीय बाल पुरस्कार प्राप्तवद्भिः वीरबालैः सह मिलिष्यति। एषः राष्ट्रपति पदासीना द्रौपदी मुर्मू ह्यः 29 छात्रान् सम्मानितवती। गृहमंत्री अमित शाह अद्य गांधीनगरे आंकिकीय फोरेंसिक इति न्यायिक विज्ञाने उत्कृष्टता केन्द्रे व्यावहारिक न्यायिक विज्ञान विषये अन्ताराष्ट्रीय सम्मेलनस्य करिष्यति उद्घाटनम्। अद्यारभ्य सामान्य जनाः अपि अयोध्यायां श्रीराममन्दिरे रामलला दर्शनं कर्तुं शक्नुवन्ति। ह्यः प्राणप्रतिष्ठानन्तरम् अद्यारभ्य बृहत् संख्यायां यास्यन्ति तत्र श्रद्धालवः। उत्तरभारते शैत्यप्रकोपः 3 दिनानि यावत् अनुवर्तते शैत्यस्थितिः। ऋतुविज्ञान विभागेन 5 दिनानि यावत् घननीहारः आच्छादितः भविष्यति इति अनुमीयते। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः। अद्य नेताजी सुभाषचन्द्र बोस वर्यस्य जयन्ती अस्ति। अद्यतने एतस्मिन् विशिष्टे अवसरे प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ल्याः रक्तदुर्गे 9 दिवसीयं पराक्रमदिवसम् उद्घाटयेत्। नेताजी वर्यस्य सम्मानने पराक्रमदिवसः 19अधिक-द्विसहस्रतमवर्षात् आरभ्य प्रतिवर्षम् आमान्यते। उद्घाटन समारोहे ऐतिहासिकघटनाः सांस्कृतिकरिक्थानि च परिलक्षितानि करिष्यन्ते। कार्यक्रमे प्रधानमंत्री पर्यटन मन्त्रालयद्वारा आयोजितस्य भारतपर्वणः आंकिकीयस्वरूपम् उद्घाटयेत्। एतस्मिन् पर्वणि गणतन्त्रदिवसम् आलक्ष्य निर्दर्शनानि अथ सांस्कृतिकप्रदर्शनानि समेत्य राष्ट्रस्य विविधताः प्रदर्शयिष्यन्ते। आयोजने एतस्मिन् दर्शकानां प्रवेशः निःशुल्कं भविष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य ऐषमः प्रधानमंत्री राष्ट्रीय बाल पुरस्कारेण सम्मानितैः 19 संख्याकैः असाधारण प्रतिभावद्भिः वीरबालैः सह मेलनं कुर्यात्। असौ अद्य एतैः वीरबालैः सह संवादं कुर्यात्। पुरस्कार विजेतारः 26 जनवरी दिनाङ्के गणतन्त्रदिवसीये पथसञ्चलने सम्मिलिताः भवेयुः। प्रधानमंत्री नरेंद्र मोदी सोमवासरे अयोध्यातः प्रत्यागमनानन्तरं प्रधानमंत्री सूर्योदय योजनाम् उद्घोषितवान्। अस्याः योजनायाः अन्तर्गतं 1 कोटि गृहाणाम् अट्टालिकासु सौरोर्जायन्त्रस्थानपरः प्रथमः महन्निर्णयः अभिस्वीकृतः। प्रधानमंत्री एतदालक्ष्य एक्स इत्यस्मिन् जनसञ्चारमाध्यमे एकं लघुचलच्चित्रमपि प्रकाशितवान्। प्रधानमंत्री एतद्विषये संसूचयन् एक्स इति जनसञ्चारमाध्यमे लिखितवान् यत् सूर्यवंशोद्भूतस्य भगवतः श्रीरामस्य आलोकेन विश्वस्य सर्वे भक्तगणाः सदैव ऊर्जां प्राप्नुवन्ति। अयोध्यायां प्राणप्रतिष्ठायाः शुभावसरे मम एषः सङ्कल्पः इतोपि प्रशस्तः जातः यत् भारतवासिनां गृहछदौ तेषां स्वकीयसौरोर्जायन्त्रं भवेत्। अयोध्यातः प्रत्यागत्य अहं प्रथमं तु एतं निर्णयं कृतवान् यत् अस्माकं प्रशासनं 1 कोटि गृहाणाम् अट्टालिकासु सौरोर्जायन्त्रस्थापनाय लक्ष्यं स्वीकृत्य प्रधानमंत्री सूर्योदय योजनायाः प्रारम्भं करिष्यति। एतेन निर्धनानाम् अथ मध्यमवर्गीयाणां विद्युत् व्ययः तु न्यूनः भविष्यति, सहैव भारतम् ऊर्जाक्षेत्रे आत्मनिर्भरमपि भविष्यति। शताब्दीनां प्रतीक्षा अन्ततः समाप्ता अभवत्। अयोध्यायां स्वकीय जन्मभूमौ भगवतः श्रीरामस्य बालस्वरूपः रामलला पूर्णविधिविधानेन प्रतिष्ठितः अभवत्। यजमानरूपेण प्रधानमंत्री नरेंद्र मोदी विशेषानुष्ठाने भागग्रहणं कृतवान्। वैदिकमन्त्रोच्चारणेन सह ऐतिहासिकप्राणप्रतिष्ठासमारोहे देशस्य सर्वेपि प्रमुखाः आध्यात्मिकधार्मिकसम्प्रदायानां प्रतिनिधयः आदिवासीसमुदायानां च प्रतिनिधयः सम्मिलिताः अभवत्। रामलला इत्यस्य प्रतिष्ठया शताब्दीनां संकल्पः पूर्णः अभवत्। रामलला इत्यस्य प्राणप्रतिष्ठावसरः अत्यन्तम् अलौकिकः दिव्यानुभूतिकारकः आसीत्।
देशस्य प्रथितजनानाम् उपस्थितौ रामलला इत्यस्य प्रतिष्ठा कार्यक्रमः नव सांस्कृतिकचेतनायाः प्रतीकः अस्ति। एतत् अत्यन्तम् ऐतिहासिकं गौरवपूर्णं क्षणमस्ति यदा 500 वर्षाणां तपस्या पूर्णाभवत्। अयोध्यायां प्रभुः श्रीरामः भव्ये दिव्ये च मन्दिरे विराजितः। एतस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी, संघप्रमुखः मोहन भागवतः, उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः इत्येतान् समेत्य सन्तसमाजस्य अतिविशिष्टजनानाम् उपस्थितौ रामलला इत्यस्य श्रीविग्रहस्य प्राणप्रतिष्ठा सम्पन्ना अभवत्। एतस्मिन् अवसरे योगी आदित्यनाथः प्रधानमन्त्रिणे अयोध्यायाः राममन्दिरस्य प्रतिकृतिं समर्पितवान्। तत्रैव श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य कोषाध्यक्षः स्वामी गोविन्ददेवगिरिः भगवतः श्रीरामस्य चरणामृतं पाययित्वा प्रधानमन्त्रिणः व्रतं पूर्णं कारितवान्। अयोध्यायां रामलला इत्यस्य प्राणप्रतिष्ठानन्तरं प्रधानमन्त्री नरेन्द्र मोदी देशवासिभ्यः शुभकामनाः प्रदत्तवान्। स्वीये सम्बोधने प्रधानमन्त्री उक्तवान् यत् अधुना अस्माकं रामः आगतः अस्ति। तेन उक्तं यत् शताब्दीनाम् अभूतपूर्वधैर्यस्य असङ्ख्यबलिदानत्यागतपस्यादीनाम् अनन्तरम् अस्मत्प्रभुः श्रीरामः आगतः। आज हमारे राम आ गए हैं। सदियों की प्रतीक्षा के बाद हमारे राम आ गए हैं। सदियों का अभूतपूर्व धैर्य, अनगिनत बलिदान, त्याग और तपस्या के बाद हमारे प्रभु राम आ गए हैं। इस शुभ घड़ी की आप सभी को, समस्त देशवासियों को बहुत बहुत बधाई। प्रधानमंत्री प्राणप्रतिष्ठा कार्यक्रमे प्रभुः श्रीरामात् क्षमायाचना पुरस्सरं स्वीय वक्तव्यं प्रस्तुतवान्। मैं आज प्रभु श्री राम से क्षमा याचना भी करता हूं। हमारे पुरुषार्थ, हमारे त्याग, तपस्या में कुछ तो कमी रह गई होगी कि हम इतनी सदियों तक ये कार्य कर नहीं पाए। आज वो कमी पूरी हुई है। मुझे विश्वास है प्रभु राम आज हमें अवश्य क्षमा करेंगे। राष्ट्रपति पदासीनः द्रौपदी मुर्मुः युवभ्यः प्रविधेः दुरुपयोगविषये अवधानार्थं निवेदितवती। ह्यः नवदिल्ल्यां वीरबालेभ्यः एषः प्रधानमन्त्री राष्ट्रियबालपुरस्कारान् प्रदत्तवती। तत्रैव राष्ट्रपतिवर्या उक्तवती यत् डीप फेक इत्येतत् वित्तप्रवञ्चना अथ बालानां शोषणप्रभृतयः अपराधाः प्रविधिमाध्यमेन जायमानाः सन्ति। अस्माभिः एतस्मात् सावधानैः भवितव्यम्। सहैव प्राणप्रतिष्ठामालक्ष्य वदन्ती युवजनान् उपदिष्टवती यत् ते भगवतः श्रीरामस्य आदर्शान् स्वजीवने संधारयेयुः इति। प्रभु श्री राम की मूर्ति की अयोध्या में प्राण प्रतिष्ठा की गई है।
ये एक ऐतिहासिक दिन है। आज के दिन में ये प्रतिभावान बच्चों को पुरस्कृत करने का मुझे मौका मिला, इसीलिए मैं अपने आप को बहुत सौभाग्य मानती हूँ। धीरज रखना, बड़ों का सम्मान करना, छोटों को प्यार देना, सबको साथ लेकर चलना, संकट के समय साहस से काम लेना, मर्यादा का हमेशा ध्यान रखना और सबकी भलाई के लिए काम करना, ये सब भगवान राम के आदर्श है। हमें भगवान राम के ऐसे आदर्शों और रामायण में वर्णित जीवन मूल्यों को अपने जीवन में ढालने का संकल्प लेना चाहिए। केन्द्रीय गृह सहकारिता मन्त्री अमित शाह अद्य गुजरात राज्यस्य गान्धीनगरे राष्ट्रीय फोरेन्सिक विज्ञान विश्वविद्यालये आंकिकीय फोरेन्सिक इति न्यायिक विज्ञाने उत्कृष्टता केन्द्रे व्यावहारिक न्यायिक विज्ञान विषये अन्ताराष्ट्रीय सम्मेलनस्य उद्घाटनं करिष्यति। उद्घाटनसत्रे केन्द्रीय गृह सचिवः अजय भल्ला, राष्ट्रीय मानवाधिकार योगस्य अध्यक्षः न्यायमूर्तिः अरुण कुमार मिश्रः, गुजरातस्य च विधि न्यायमन्त्री ऋषिकेश पटेलः अपि उपस्थास्यन्ति। अद्यारभ्य सामान्यजनाः अपि अयोध्यायां श्रीराममन्दिरे रामलल्लादर्शनं कर्तुं शक्नुवन्ति। यः प्राणप्रतिष्ठानन्तरम् अद्यारभ्य बृहत्संख्यायां श्रद्धालवः तत्र गत्वा भगवतः श्रीरामस्य बालस्वरूपस्य दर्शनं करिष्यन्ति। गाज़ास्थिते जलथलनभैः इस्रायेलस्य आक्रमणे 90,100 जनाः मृत्युमुपगताः। अलमल चिकित्सालयं निकषा आक्रमणे 90,100 जनाः मृताः। अमेरिकादेशेन इस्रायेल् देशात् निर्दोष नागरिकाणां रक्षायै उक्तमस्ति। गणतन्त्रदिवसमुपलक्ष्य राजधान्यां नवदिल्ल्यां हिन्दीभवने अखिल भारतीय संस्कृतकविसम्मेलनम् आयोजितम्। दिल्ली संस्कृताकादेमी, दिल्ली मैथिली भोजपुरी अकादेमी इत्यनयोः संयुक्ततत्त्वावधाने एतत् कविसम्मेलनम् आयोजितम्। देशस्य नैकेभ्यः राज्येभ्यः संस्कृतकवयः काव्यपाठाय तत्र प्रस्तुतवन्तः। काशीम् अयोध्यामपि प्राप्य मिलेच्छैः कृतापवित्रा खलु पूर्वमेतैः शिवस्य रामस्य च पूर्वविशाला शिवस्य रामस्य च पूर्वविशाला तथापि मौनं समुपाश्रिता वयम् महानुभावेन जितारिना विना महात्मना मोहनचंद्र नाम्ना सावर्करेणापि विनान्य वीरैः स्वातन्त्र्यमेतत् कथमागतं स्यात्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।